ॐ श्री आञ्जनेयाय नमः श्री आञ्जनेय भुजङ्गप्रयातस्तोत्रम् प्रसन्नाङ्गरागं प्रभाकाञ्चनाङ्गं जगद्भीतसौर्यं तुषाराद्रिधैर्यम् तृणीभूतहेतिं रनोद्यद्विभूतिं भजे वायुपु पवित्रातमित्रम् भजे पावनं पावना नित्यवासं भजे बालबानु प्रभाचारुबासं भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासं भजे लक्ष्मण प्राणरक्षातिदक्षं भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्राम सीमाहताक्षं भजे रामनामाति सम्प्राप्तरक्षम् कृता तपादं घनक्रान्तभृङ्गम् कटिस्थोरुजङ्गम् वियद्व्याप्तकेशं भुजास्लेहिताशमं जय श्रीसमेतं भजे रामदूतं चलद्वालगातं भ्रमचक्रवालं कठोराट्टहासं भ्रभिन्नाब्जाण्डम् महासिंहनाता विशीर्ण त्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम् रणेभीषणे मे गणादे सनादे सरोषे समारोपनामित्रमुख्ये खगानं गणानां सुरानं च मार्गे नतन्तं समन्तं हनुमन्तमीडे गनद्रत्नजं बारिदम्बोळिबारं गणदन्तनिर्दूतकालोऽग्रदन्तम् पदाघातबीताब्धिभूतादिवासं रणक्षोनिदक्षं भजे पिङ्गलाक्षम् महाग्राहापीडां महोत्पातपीडं महारोगपीडां महातीव्रपीडाम् महा हरत्यस्तु ते पादपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय जराभारतो भूरिपीडां शरीरे निराधारणारूढगाढप्रतापी भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु प्रभो मे दयालो महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत् निजम् राघवस्य कथं ज्ञायते मादृशे नित्यमेव प्रसीदप्रभोवा नरेन्द्रो नमस्ते नमस्ते महासत्त्ववाहायतुभ्यम् नमस्ते महावज्र देहाय तुभ्यं नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्थ्यकार्याय तुभ्यं नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा राम भक्ताय तुभ्यम हम हनुमदुजंग प्रयात प्रभाते प्रदोषे पिवाचाधरात्रे मर्त्य पतन्न स्नि प्रमुक्त गजालो सदा सर्वदा राम भक्ति प्रयाति सदा सर्वदा राम भक्ति प्रयाति इति श्रीमद् आञ्जनेय भुजङ्गप्रयातस्तोत्रम् सम्पूर्णम् ॐ श्री आञ्जनेयाय नमः